श्री गुरुभ्यो नमः। उपनिषद संदर्भः पठनीयः अस्ति। छान्दोग्ये पंचमाध्याये एकादशे खण्डे इदम् आरभ्यते। आख्यायिकापूर्वकम् आरभ्यते। प्राचीनशालः औपमन्यवः सत्ययज्ञः पौलुषिः इन्द्रद्युम्नः भाल्लवेयः जनः शार्कराक्षः बुडिलः आश्वतराश्विः ते हैते महाशालाः इति पंच पुरुषाः उक्ताः। प्राचीनशालः इति नाम औपमन्यवः, उपमन्योः अपत्यं प्राचीनशालः। एवं सत्ययज्ञः पौलुषिः इन्द्रद्युम्नः भाल्लवेयः जनः शार्कराक्षः बुडिलः आश्वतराश्विः, अश्वतराश्वस्य पुत्रः आश्वतराश्विः। एते महाशालाः महाश्रोत्रियाः समेत्य मीमांसां चक्रुः। को न आत्मा किं ब्रह्मेति इत्यारम्भः। प्रकरणारम्भः एवमस्ति। इदं न विषयवाक्यं, प्रकरणमारब्धं तावदेव। एवं जिज्ञासमानाः एते किमकुर्वन् इत्युक्ते तेह सम्पादयान् चक्रुः। उद्दालको वै भगवन्तः अयम् आरुणिः सम्प्रति इमम् आत्मानं वैश्वानरमध्येति तगुं हन्त अभ्यागच्छाम इति तम् अभ्याजग्मुः। कः अर्थः? तेह सम्पादयान् चक्रुः इत्युक्ते आत्मनः उपदेष्टारं सम्पादयान् चक्रुः इति योजनीयम् इति भाष्ये। जिज्ञासितस्य तस्य उपदेष्टारं सम्पादयान् चक्रुः कः वर्तते तर्हि? उद्दालको वै भगवन्तः अयम् आरुणिः। उद्दालकः आरुणिः सम्प्रति इमम् आत्मानं वैश्वानरम् अध्येति इत्युक्ते तच्चिन्तनं करोति, उपास्ते इति वा। तं गच्छामः, तन्निकटं गच्छामः इति तत्र गतवन्तः। सः सम्पादयान् चकार। सः इत्युक्ते अयम् आरुणिः उद्दालकः। आरुणिः सम्पादयान् चकार, तत्र चिन्तितवान् इत्यर्थः। किं चिन्तितवान्? प्रक्ष्यन्ति माम् इमे महाशालाः महाश्रोत्रियाः, एते प्रश्नं करिष्यन्ति मां, तेभ्यः न सर्वमिव प्रतिपत्स्ये। तेभ्यः सर्वं, तेषां जिज्ञासितं सर्वं वक्तुम् अहं समर्थो न भवामि। हन्ताहम् अन्यम् अभ्यनुशासामि इति, अतः अन्यं निर्दिशामि इति सः चिन्तितवान्। अतः पूर्णतया वक्तुं सः नोत्सहते। तान् होवाच अश्वपतिर्वै भगवन्तः अयं कैकेयः सम्प्रति इमम् आत्मानं वैश्वानरमध्येति। अश्वपतिः नाम कश्चन राजा वर्तते। सः पूर्णतया इमम् आत्मानं भवद्भिः जिज्ञासितं नाम वैश्वानरविद्योपासकं निर्दिष्टवान्। सम्प्रति इमम् आत्मानं वैश्वानरम् अध्येति तगुं हन्त अभ्यागच्छाम इति। वयं मिलित्वा तम् अनुगच्छामः इति तं अभ्याजग्मुः, तस्य निकटं गतवन्तः। इदानीं तत्र अश्वपतिः इति राजा, अयमेव अस्य उपदेष्टा इदानीं वर्तते। तेभ्यः जिज्ञासया प्राप्तेभ्यः पृथक् अर्हाणि कारयान् चकार। अर्हाणि इत्युक्ते सत्कारान् कृतवान्। सः प्रातः सञ्जिहानः उवाच। प्रातः इत्युक्ते ते व्यवस्थादिकं कृत्वा प्रातः उत्थाय, सञ्जिहानः इत्युक्ते निद्रां त्यजन् इत्यर्थः। प्रातः सञ्जिहानः उवाच। आम् एवं। न मे स्तेनो जनपदे न कदर्यो न मद्यपो न अनाहिताग्निः न अविद्वान् न स्वैरिणी कुतः यक्ष्यमाणो वै भगवन्तः अहमस्मि। यावदेकैकस्मा ऋत्विजे धनं दास्यामि तावत् भवद्भ्यो दास्यामि वसन्तु भगवन्तः इति राज्ञः उपचारं पश्यन्तु। सः राजा उवाच, न मे स्तेनो जनपदे, मम राज्ये स्तेनो नास्ति, न कदर्यः, कदर्यो नाम कृपणः, अदाता इत्यर्थः, न कदर्यः न मद्यपः
न अनाहिताग्निरेव नास्ति इति तस्य राज्ये पश्यन्तु न अविद्वान् नास्ति न अविद्वान् न स्वैरी नाम विटः नास्ति स्वैरिणी कुतः विटः स्वैरी नास्ति चेत् स्वैरिण्याः कार्यं नास्ति अतः स्वैरिणी अपि नास्ति स्वैरिणी कुतः एवं राज्यम् एवं सुस्थं तिष्ठति इत्युक्ते तत्र कारणम् अहमेव स्वयं अस्मिन् मार्गे अस्मि यक्ष्यमाणो ह वै भगवन्तः अहमस्मि यावद् तत्र ऋत्विजः निर्णीतः अतः ऋत्वित्वेन भवतां वर्णनं कर्तुं न शक्यते अतः कथं सम्प्रदायः इत्युक्ते यावद् एकैकस्मै ऋत्विजे अहं धनं दास्यामि तावद् भवद्भ्यो दास्यामि वसन्तु भगवन्तः इति अत्रैव तिष्ठन्तु इति उक्तवान् ते होचुः ब्राह्मणाः इदानीं राजानं वदन्ति ते होचुः येन हैवार्थेन पुरुषश्चरेत् तगुंहैव वदेत् आत्मानमेव इमं वैश्वानरं सम्प्रत्यध्येषि तमेव नो ब्रूहि इति पश्यन्तु येन अर्थेन येन प्रयोजनेन पुरुषश्चरेत् पुरुषः यत् प्रयोजनम् उद्दिश्य अन्यम् उपसर्पति इदानीं वयं किमर्थमत्र आगताः वैश्वानरविद्याम् अध्येतुम् आगताः स्मः अतः न तु सुखवासाय आगताः अतः तमेव आत्मानम् अस्माकं त्वं वदेः इति ते ऊचुः येन हैव अर्थेन पुरुषश्चरेत् चरेत् इत्यस्य अन्यम् उपगच्छेत् इति भाष्यकारैः अर्थः कृतः तगुंहैव वदेत् तदेव वक्तव्यम् अन्यत् सर्वम् उक्त्वा प्रयोजनं नास्ति राज्यस्य सौस्थ्यम् इदानीं भवतु सम्यगेव परन्तु अस्माकम् आत्मानमेव वदेत् इदानीम् आत्मानमेव इमं वैश्वानरं सम्प्रत्यध्येषि तस्य उपासकः भवान् अस्ति इति जानीमः तमेव नो ब्रूहि इति तान् होवाच प्रातर्वः प्रतिवक्ता अस्मि प्रातः श्वः प्रातः अहं वक्ष्यामि प्रतिवक्ता भविष्यामि तेह पश्चाद्दिने परदिने तेह समित्पाणयः पूर्वाह्ने प्रतिचक्रमिरे पूर्वाह्ने समित्पाणयो भुक्त्वा सविनयाः एते ब्राह्मणाः राजानं गतवन्तः तत् सम्प्रदायस्तथैव खलु अन्यश्च सम्प्रदायः इदानीं सूच्यते तान् अनुपनीयैव एतदुवाच इति इदानीम् इतः परम् उपदेशं करिष्यति परन्तु अनुपनीय उपनयनमकृत्वा इत्यस्य अर्थः कः इदानीम् एतावत्पर्यन्तम् उपनयनं न कृतवन्तो वा प्राप्तवन्तो वा इत्युक्ते तथा न अत्र वेदाध्ययनाङ्गभूतम् उपनयनम् अस्माकं प्रसिद्धम् उपनयनम् इदं तु इदानीं विद्योपदेशाङ्गभूतं किञ्चित् उपनयनम् इति वर्तते तदेव मुण्डके उक्तरीत्या समित्पाणि श्रोत्रियं ब्रह्मनिष्ठम् इत्यादिना यदिदानीम् अस्माकं अनुष्ठाने दृश्यते तद् उपनयनमिति उपगमः इत्यपि उच्यते खलु तदेव उपनयनमित्युच्यते तत्र क्षत्रियेण ब्राह्मणः नोपनेतव्यः इति सूचनाय इदमुक्तं अनुपनीयैव एतदुवाच तैः समित्पाणयः ते गताः तावदेव उपनयनक्रिया नापेक्षते इति इदानीम् उपदेशप्रक्रिया आरभ्यते प्रथमतः एकैकम् आहूय त्वं किं करोषि इति पृच्छति पूर्वोक्तरीत्या ह्यः उक्तरीत्या वैश्वानरस्य आत्मनः एकैकम् अंशम् एकैकः जानाति तद् उपास्ते समग्रं न एकोपि तेषु आगतेषु एकोपि समग्रं न जानाति तर्हि एवं न कर्तव्यं तद् एकैक उपासनं निन्दित्वा समग्रतया कर्तव्यम् इत्यभिप्रायेण न हि निन्दान्यायेन अत्र वैश्वानरोपासनम् उपदिशति इति ग्रन्थक्रमः इदानीम् अवगन्तुं शक्यते क्रमेण औपमन्यव कं त्वम् आत्मानमुपास्ये इति एकम् आहूय पृष्टवान् राजा हे औपमन्यव कं त्वम् आत्मानमुपास्ये इति दिवमेव भगवः राजन् इति होवाच दिवम् आत्मानमुपास्ये दिवि द्युलोके द्युलोकदृष्टिरेव मया क्रियमाणा अस्ति आत्मनि होवाच एष वै सुतेजा आत्मा वैश्वानरो इत्युक्ते यः द्युलोकः वर्तते सः सुतेजस्तु विशिष्टः वैश्वानर एव आत्मा वैश्वानरो यं त्वम् आत्मानम् उपास्ये इति राजा वदति तस्मात् तव सुतं प्रसुतम् आसुतं कुलं दृश्यते
त्वया यत् क्रियते तत् एकः अंशः जातः वैश्वानरस्य आत्मनः उपासनस्य समग्रोपासनस्य एक एव अंशः जातः तदपि न विफलं तस्मात् तव सुतं प्रसुतं आसुतं कुले दृश्यते अत एव तव कुले सुतं प्रसुतं सुतम् इत्युक्ते सुतः पुत्रः इत्यर्थो न सुतम् इत्युक्ते अभिषुतं सोमरसः इत्यर्थः प्रसुतं सुतशब्देन सोमरसः उच्यते सुतं प्रसुतम् आसुतम् इत्यनेन भाष्यकारैः किं कृतं सोमरसस्य विशिष्टप्रयोगाः अनेकसंस्थाः भवन्ति खलु एतत् सर्वं तव कुले दृश्यते तर्हि तत्र अवान्तरम् एकदेशोपासनमपि विधीयते वा न विधीयते तथा नोक्तं समग्र उपासनविधाने एव तात्पर्यम् इदं सर्वं मध्ये अर्थवादः इत्येव तत्र अङ्गे फलश्रुतिः इत्यपि वक्तुं न शक्यते अर्थवादत्वे सति कथम् अर्थवादत्वं वक्तव्यम् एवम् एकैकस्यैव फलं अङ्गे फलश्रुतिरेव खलु अर्थवादः अङ्गे एव फलश्रुतिः इयम् अङ्गमेव किल सर्वाङ्गविशिष्टः वैश्वानरः वस्तुगत्या अयं वक्ष्यमाणम् उपासनं सर्वाङ्गविशिष्टं तदेव उपासनम् इदानीम् उपदेष्टव्यमस्ति तदर्थं पश्यामि पुनः भाष्यं पश्यामि तत्र कथं योजितमिति पुनः द्रष्टव्यं विस्मृतम् अस्तु इदानीं मूलार्थम् उक्त्वा अग्रे गच्छामि अत्स्य अन्नं पश्यसि प्रियम् अत्यन्नं पश्यति प्रियं भवत्यस्य ब्रह्मवर्चसं कुलेय एवम् आत्मानं वैश्वानरम् उपास्ते फलश्रुतिवद् अर्थवादः अत्स्य अन्नं त्वम् अन्नम् अत्सि पश्यसि प्रियं त्वम् एवम् एकांशेन उपासनं कुर्वन् त्वम् अन्नम् अत्सि प्रियं पश्यसि त्वमेव तथा इति न अत्यन्नं पश्यति प्रियं यः एवं एतम् आत्मानं कुर्वन् वर्तते न केवलं त्वम् अत्यन्नं यः एवं करोति सोऽपि अन्नम् अत्ति प्रियं पश्यति इदम् आवर्त्यते इतः परम् इदं वाक्यं प्रतिपर्यायम् आवर्त्यते पुनः पुनः अर्थवर्णनं न क्रियते समाना रीतिः उपनिषत्सु सा रीतिः द्रष्टुं शक्यते अस्य ब्रह्मवर्चसं कुलेय एवम् आत्मानं वैश्वानरम् उपास्ते इत्युक्त्वा एतावत्पर्यन्तं तस्य स्तुतिं कृत्वा इतः परं निन्दा क्रियते मूर्धात्वेष आत्मनः इति होवाच मूर्धा खलु परन्तु सम्यगेव परन्तु यत् त्वया उपास्यते तद् वैश्वानरस्य आत्मनः मूर्धैव केवलं सुतेजस्त्वविशिष्टः द्विलोकः सुतेजस्त्वगुणविशिष्टः द्विलोकः यः त्वया उपास्यते आत्मत्वेन सः वैश्वानरस्य केवलं मूर्धभागमात्रम् इति उक्त्वा मूर्धात्वेष आत्मनः इति होवाच मूर्धाते व्यपदिश्यत् यन्मां नागमिष्यः इति इदानीं सम्यक् जातं यत् त्वया मां प्रति आगतं यदि मां प्रति आगत्य अस्य सामग्र्येण उपासनं त्वया न ज्ञातं स्यात् तर्हि तव एतावन्मात्रं कुर्वतः किञ्चित् सम्यक् भवति परन्तु मूर्धपातो भविष्यति मूर्धपातो भवितुमर्हति स्म इदानीं तु न भविष्यति यथा मया समग्रम् उपदिश्यते खलु इति इयमेव शैली अग्रे ज्ञातव्या इदं समाप्तम् अथ होवाच सत्ययज्ञं पौलुषीं प्राचीनयोग्य इदं पदम् ऐतरेये आगतमस्ति तैत्तिरीये आगतं प्राचीनयोग्य इति प्राचीनयोग्य कं त्वम् आत्मानम् उपास्ये इति आदित्यमेव भगवो राजन् इति होवाच एष वै विश्वरूपः आत्मा विश्वरूपः इति आदित्यः एव उच्यते सूर्यः आत्मा वैश्वानरो यं त्वम् आत्मानम् उपास्ये इदानीं यं त्वम् आत्मानम् उपास्ये सः केवलं विश्वरूपः आत्मा वैश्वानरो तस्मात् तव बहु विश्वरूपं कुले दृश्यते सर्वम् अग्रे तुल्यरीत्या प्रवृत्तो अश्वतरीरथो दासी निष्कः अत्स्य अन्नं पश्यसि प्रियम् अत्यन्नं पश्यति प्रियं भवत्यस्य ब्रह्मवर्चसं कुलेय एतमेवम् आत्मानं वैश्वानरम् उपास्ते चक्षुष्वेतदात्मनः इति परन्तु इदं किं भवति वैश्वानरस्य केवलं चक्षुर्मात्रं भवति एवञ्च विश्वरूपत्वविशिष्टः यः आदित्यः आदित्यलोकः
सः कः भवति इत्युक्ते वैश्वानरस्य केवलं चक्षुरेव चक्षुष्वेतदात्मनः इति होवाच अन्धो अभविष्यः यन्मां नागमिष्यः इति पूर्ववत् एतावन्मात्रं यदि त्वम् उपास्ये तर्हि तव अन्धत्वं भवितुमर्हति अतः एवं न कर्तव्यम् अग्रे अथ होवाच इन्द्रद्युम्नं भाल्लवेयं वैयाघ्रपद्य कं त्वमात्मानम् उपास्ये इति वायुमेव भगवो राजन् इति होवाच वायुलोकम् उपास्ये एष वै पृथग्वर्त्मात्मा एषः वायुः पृथग्वर्त्मस्वरूपः पृथग्वर्त्मा इत्यस्य नानागतिः इत्यर्थः वायुस्तु नानागतिस्वभावः पृथग्वर्त्मात्मा वैश्वानरो यं त्वमात्मानम् उपास्ये तस्मात् त्वां पृथक् बलयः आयान्ति नाना भागेभ्यः बलयः त्वत्सकाशम् आयान्ति बलि आयान्ति पृथक् किमस्ति पृथक् रथश्रेणयो अनुयन्ति पृथक् रथश्रेणयः अनुयन्ति इदं समानम् अस्य अन्नं पश्यसि प्रियम् अन्नं पश्यति अत्यन्नं पश्यति प्रियं भवत्यस्य ब्रह्मवर्चसं कुलेय एतमेवम् आत्मानं वैश्वानरम् उपास्ते इदानीं निन्दां कृत्वा वदति प्राणस्त्वेष आत्मनः इति होवाच प्राणस्ते उदगमिष्यत् यन्मां नागमिष्यः मां प्रति यदि नागच्छेत् नागतवान् स्याः त्वं तर्हि प्राणगमनमेव भविष्यति अथ होवाच जनं शार्कराक्ष्य कं त्वमात्मानमुपास्ये इत्याकाशमेव भगवो राजन्निति होवाच एष वै बहुलः आत्मा वैश्वानरो यम् एष वै बहुलः आकाशः बहुलत्वविशिष्टः आकाशलोकः बहुलत्वविशिष्टः आत्मा वैश्वानरो लोकः इत्येव प्रायेण व्यवहारः आकाशलोकः लोकः इति अन्तरिक्षलोकः इति स्वीक्रियताम् आत्मा वैश्वानरो यं त्वम् आत्मानम् उपास्ये तस्मात् त्वं बहुलोऽसि प्रजया च धनेन च पूर्वदेव अत्स्यन्नं पश्यसि प्रियम् अत्यन्नं पश्यति प्रियं भवत्यस्य ब्रह्मवर्चसं कुलेय एतमेवम् आत्मानं वैश्वानरम् उपास्ते सन्देहस्त्वेष आत्मनः इति होवाच सन्देहः अयं यः आकाशः वर्तते सः मध्यभागः वैश्वानरस्य सन्देहः इत्युक्ते मध्यभागः इत्यर्थः तदेव सन्देहस्त्वेष आत्मनः इति होवाच सन्देहस्ते व्यशीर्यत् यन्मां नागमिष्यः इति पूर्वदेव अथ होवाच अन्तिमम् अथ होवाच बुडिलम् अश्वतराश्विं वैयाघ्रपद्य कं त्वम् आत्मानमुपास्ये इति अप एव भगवो राजन्निति होवाच एष वै रैरात्मा इदं जलं रैरात्मा रयित्वविशिष्टः रयित्वविशिष्टः वैश्वानरस्य एकः भागः इति यं त्वं जलं अप इति अपः आत्मानमुपास्ते आपः इति यदस्ति याः वर्तन्ते ताः रयित्वगुणविशिष्टः वैश्वानरः इति तथा सर्वत्र एवमेव रीति यं त्वम् आत्मानमुपास्ते तस्मात् त्वं रयिमान् पुष्टिमानसि अतः त्वं रयिमानसि पुष्टिमानसि अत्स्यन्नं पश्यसि प्रियम् अत्यन्नं पश्यति प्रियं भवत्यस्य ब्रह्मवर्चसं कुलेय एतमेवम् आत्मानं वैश्वानरम् उपास्ते वस्तिस्त्वेष आत्मा रैः इति किञ्चित् प्रश्नोपनिषदि उच्यते खलु अन्नमिति उच्यते किमपि स्वीक्रियतां तावत् रै अन्नमित्येव स्वीक्रियतां पुष्टो भवति इत्युक्तम् अन्नम् इदानीं तत्र निन्दा क्रियते वस्तिस्त्वेष आत्मनः इति होवाच इदं रयित्वगुणविशिष्टः गुणविशिष्टाः आपः आत्मत्वेन त्वया उपासिताः खलु तत् किं भवति वैश्वानरस्य आत्मनः वस्तिदेशः भवति इति होवाच वस्तिस्ते व्यभेत्स्यत् यन्मां नागमिष्यः अथ होवाच उद्दालकीम् आरुणीं गौतम कं त्वम् आत्मानमुपास्ये इति पृथिवीमेव भगवो राजन्निति इदम् अयम् अन्तिमपर्यायः इति भवति
पृथिवीमेव राजन् भगवो राजन् इति होवाच एष वै प्रतिष्ठात्मा वैश्वानरो यं त्वम् आत्मानमुपास्ते प्रतिष्ठात्वगुणविशिष्टः वैश्वानरः आत्मा तस्मात् त्वं प्रतिष्ठितोऽसि प्रजया च पशुभिश्च अत्स्यन्नं पश्यसि प्रियम् अत्यन्नं पश्यति प्रियं भवत्यस्य ब्रह्मवर्चसं कुलेय एतमेवम् आत्मानं वैश्वानरम् उपास्ते पादौ त्वेताव आत्मनः इति एतत् पादमात्रं वैश्वानरस्य इति होवाच पादौ ते व्यम्लास्येतां यन्मां नागमिष्येत व्यम्लास्येतां व्यम्लास्येतां कोऽपि अर्थः स्यात् अस्तु शिथिलं न अभविष्यत् दुर्बलम् अभविष्यति दुर्बलं शिथिलम् अभविष्यत् तदेव इति एतावता तेषाम् एकैकोपासनं श्रुतं तदेकैकं वैश्वानरस्य कः कः भागः इति तदा एव उक्तम् अनेन अश्वपतिना उक्तम् इदानीम् अश्वपतिः वदति तान् होवाच एते वै खलु यूयं पृथगिव इमम् आत्मानं वैश्वानरं विद्वांसः वैश्वानरस्य उपासकाः पृथगेव एकैकं भागम् उपासितवन्तः भवन्तः तान् होवाच एते वै खलु यूयं पृथगिव इमम् आत्मानं वैश्वानरं विद्वांसो अन्नमत्थ एवं विद्वांसः भवन्तः अन्नं भक्षयन्ति अत्र अन्नं मध्ये मध्ये आगच्छति खलु तस्य किं तात्पर्यम् इत्युक्ते इदम् अग्रे प्राणाग्निहोत्रं च वदिष्यति प्राणाग्निहोत्रं नाम अस्माभिः प्राणाहुतिः क्रियते भोजनकाले एतत् उपासनं कुर्वन्तः प्राणाहुतिः कर्तव्या तदेव वैश्वानरोपासनस्य सम्प्रदायः अतः अन्नमत्सि इति वदति एकैकम् आत्मानं वैश्वानरस्य आत्मनः सामग्र्येण चिन्तनं कर्तुम् अज्ञात्वा एकैकं भागं केवलं जानन्तः एतावत्पर्यन्तम् अन्नम् अशितवन्तः यस्तु एतमेवं प्रादेशमात्रम् अभिविमानम् आत्मानं वैश्वानरम् उपास्ते स सर्वेषु लोकेषु सर्वेषु भूतेषु सर्वेषु आत्मस्व अन्नमत्ति इदमेव अस्माकं विषयवाक्यं यस्तु एतमेवं प्रादेशमात्रम् अभिविमानम् आत्मानं प्रादेशमात्रम् इत्यस्य अनेकप्रदेशवन्तं अत्रैव इदमेव पदं क्लेशं जनयति इत्युक्ते ब्रह्मनिर्णयं कर्तुम् अत्र झटिति ब्रह्मनिर्णयो भवति इति न मन्तव्यम् अत्र प्रादेशमात्रम् इति पदं मात्रच् प्रत्ययान्तं परिमाणं बोधयति द्वयसच् दध्मच् मात्रचः इति परिमाणं बोधयन्ति एते षट् प्रत्ययाः तर्हि प्रादेशमात्रपरिमाणवन्तं परिच्छिन्नपरिमाणं बोधयति किल तस्मात् तत्र शङ्का जायते अपि च अग्रे अत्र वस्तुगत्या अत्र पूर्वपक्षकाले अनेककोटिकः संशयः उक्तः सर्वापि कोटिः समर्थ्यते पूर्वपक्षिणा परन्तु वस्तुगत्या पूर्वपक्षिणां मुख्यपूर्वपक्षः वैश्वानर अग्निरयम् अत्र वैश्वानर अग्निरेव अत्र उपास्यः इत्येव सः पक्षः सम्यक् प्रबलः कर्तुं शक्यते च यतः अग्रे प्राणाग्निहोत्रं श्रावयिष्यति प्राणाग्निहोत्राभिप्रायेणैव इदं प्राणाग्निहोत्रसम्बन्धी इदम् उपासनं वर्तते प्राणाहुतिः तत्सर्वं पश्यामश्चेत् तत्र वैश्वानर अग्नि अधिकरणकः होमः सः एवं वैश्वानर अग्नि अधिकरणकः प्राणाय स्वाहा अपानाय स्वाहा इत्यादि प्राण अपानादि देवताकः अयं होमः चतुर्थ्या देवतात्वं ज्ञायते चतुर्थ्यन्तेन प्राणाय स्वाहा अपानाय स्वाहा इत्यादि चतुर्थ्या देवतात्वं ज्ञायते तत्तद्देवताकः वैश्वानर अग्नि अधिकरणकः होमः खलु अयं तत्सम्बन्धी इदम् उपासनम् इति स्फुटं प्रतीयते तर्हि झटिति परमात्मनिर्णयः अत्र न कर्तुं शक्यते इति स्थितिरस्ति तदर्थमेव प्रश्नः अत्र चिन्तनम् आरब्धं प्रादेशमात्रम् अभिविमानम् आत्मानं वैश्वानरम् उपास्ते यः एवं वैश्वानरम् तत्र समग्रं मया वक्ष्यमाणरीत्या समग्रं सामग्र्येण यः वैश्वानर उपासनं करोति अभिविमानम् इत्युक्ते
अभिमानविषयः इत्यर्थः अभिविमानं अभिमानविषयभूतम् इत्यर्थः वैश्वानरम् उपास्ते नाम चिन्तनविषयभूतम् इत्यर्थः प्रकृते उपास्ते स सर्वेषु लोकेषु सर्वेषु भूतेषु सर्वेषु आत्मस्व अन्नमत्ति इदं सिद्धान्ति स्वमते स्वपक्षे लिङ्गं प्रदर्शयति परमात्मलिङ्गम् इति यः सामग्र्येण वैश्वानरम् उपास्ते सः केवलं तत्रैव स्वकीयमेव अन्नमत्ति इति न सर्वेषु लोकेषु सर्वेषु भूतेषु सर्वेषु आत्मसु अन्नमत्ति यः यत्र कुत्रचित् अन्नमत्ति सः अयमेव इति सर्वात्मभावः उपासनाफलत्वेन श्राव्यते तस्य हवा एतस्य आत्मनो वैश्वानरस्य इदानीम् उपासना सामग्र्यं कथम् इति प्रदर्शयति तस्य हवा एतस्य आत्मनो वैश्वानरस्य मूर्धैव सुतेजाश्चक्षुर्विश्वरूपः प्राणः पृथक् वर्त्मा सन्देहो बहुलो बस्तिरेव रैः पृथिव्येव पादौ उर एव वेदर्लोमानि बर्हिर्हृदयङ्गार्हवत्यो मनोन्वाहार्यपचनः आस्यमाहवनीयः इति उपासनाविषयं निर्दिशति इदं वाक्यम् उपासनाविषयपरं किं वदति तस्य हवा एतस्य आत्मनो वैश्वानरस्य मूर्धैव सुतेजाः सुतेजत्वविशिष्टः द्विलोकः मूर्धैव चक्षुः विश्वरूपः आदित्यः विश्वरूपः आदित्यः प्राणः पृथक् वर्त्मात्मा वायुः पृथक् वर्त्मात्मा यः वायु पृथक् वर्त्मात्मत्वविशिष्टः यः वायुः इत्युक्ते सः साक्षात् तत्र वाचकशब्दो न गुणप्रकारकशब्दः सुतेजाः इत्युक्ते सुतेजस्त्वगुणविशिष्टो द्विलोकः इत्येवं ग्राह्यं केवलं रूढं पदमिति न मन्तव्यम् एवं सुतेजाः इति पदेन किमर्थं द्विलोकः उपस्थाप्यते इत्युक्ते गुणप्रकारकबोधाय सुतेजस्त्वविशिष्टः यः द्विलोकः सः अस्य वैश्वानरस्य आत्मनः मूर्धैव विश्वरूपत्वविशिष्टः यः गुणविशिष्टो यः सूर्यः एवं विश्वस्मिन् सः रश्मिभिर्व्याप्तः खलु विश्वरूपत्वविशिष्टः यः सूर्यः सः वैश्वानरस्य आत्मनः चक्षुः एवं पृथक्वर्त्मात्मत्वविशिष्टः पृथक्वर्त्मात्मा नाम नानागतिस्वरूपः स्वरूपत्वविशिष्टो यो वायुः सः अस्य वैश्वानरस्य आत्मनः प्राणः एवञ्च किं क्रियमाणमस्ति वैश्वानरात्मा इति किञ्चित् पुरुषस्वरूपमिव परिकल्प्य इदम् उपासनं प्रवर्तते इति ज्ञायते अनन्तरं सन्देहो बहुलत्वविशिष्टः आकाशः अस्य वैश्वानरस्य मध्यभागः सन्देहः बस्तिरेव रैः रयित्व अन्नत्वविशिष्टः नाम अन्नत्वमिति न पोषकत्वविशिष्टः इति वक्तुं उचितं पोषकत्वगुणयोगेन सः शब्दः प्रवृत्तः तत्र लिङ्गमपि आसीत् अत एव पुष्टिं प्राप्तवान् इति फलमुक्तं किल पोषकत्वविशिष्टो यो याः आपः अत्र धर्मी आपः धर्मिणः पोषकत्वविशिष्टाः याः आपः ताः अस्य वैश्वानरस्य आत्मनः वस्तिः पृथिव्येव पादौ वैश्वानरस्य पादौ पृथिवी एव उर एव वेदिः तत् किम् इत्युक्ते इदानीं पश्यन्तु अग्निहोत्रं प्रति आगतम् प्राणाग्निहोत्रम् इति वदामः खलु प्राणाहुतिक्रिया तत्सम्बन्धी एव इदम् उपासनं तर्हि प्राणाहुतिक्रियायाम् अग्निहोत्रत्व आरोपोपि क्रियते प्राणाग्निहोत्रम् इति कुतः उच्यते इत्युक्ते काल्पनिकम् अग्निहोत्रत्वम् अग्निहोत्रस्य ये धर्माः ते अतिदिश्यन्ते इति न तेषाम् अधिदेशो न भवति यतः काल्पनिकमिदं खलु तस्मात् आरोप्यन्ते अग्निहोत्रधर्माः केचन अग्निहोत्रे वेदिः भवति बर्हिः भवति एतत् सर्वं किम् इत्युक्ते अत्र उर एव वेदिः अस्य अग्निहोत्रस्य यः वेदिः सः वैश्वानरस्य आत्मनः उरोभागः उर एव वेदिः लोमानि बर्हिः अग्निहोत्रे बर्हिः यदस्ति तदस्य लोमानि रोमविशेषाः वैश्वानरस्य एवं भवति अनन्तरं गार्हपत्याग्निः यः वर्तते तत् अस्य हृदयं अन्वाहार्यपचनः दाक्षिणाग्निः यः वर्तते तत् वैश्वानरस्य आत्मनः मनः आहवनीयाग्निः कः आस्यं
वैश्वानरस्य आत्मनः हास्यम् एवं रूपेण अग्निहोत्रसम्बन्धिनः केचन पदार्थाः अपि अत्र आरोपिताः वर्तन्ते। एवं चिन्तनीयम्। एवं चिन्तयन् किं कुर्यात् इत्युक्ते तद् यद् भक्तं प्रथमम् आगच्छेत् तद् होमीयम्। अत्र इतोपि बहु दूरमस्ति इदं प्रकरणं। प्रायेण अद्य प्रकरणवर्णनेनैव कालः समाप्यते इति भाति, परन्तु इदं ज्ञातव्यम्, अन्यथा तत्र केवलं परोक्षरूपेण अधिकरणं पठित्वा प्रयोजनं नास्ति। एतद्व्याजेन उपनिषत्सन्दर्भः अपि ज्ञातव्या एव खलु। प्रायेण सर्वाण्यधिकरणानि यदा समाप्यन्ते छान्दोग्ये बृहदारण्यके च यदस्माभिर्न पठितं तदपि प्रकरणं प्रायेण समाप्तमेव भवति। इतस्ततः मध्ये मध्ये आगच्छति। एतस्य प्रकरणस्य पूर्वं पञ्चाग्निविद्याप्रकरणमासीत्। तत् प्रकरणमादायैव तदन्तरप्रतिपत्तौ रम्भति सम्परिष्वक्तः इति तृतीयाध्याये अधिकरणं प्रवर्तते। एवञ्च तदा तदा तत् सन्दर्भं पश्यामः। इदानीम् एवं वैश्वानरोपासनस्य चिन्तनीयान् अंशान् उक्त्वा किं वदति, एवं चिन्तयन् किं कुर्यात् वैश्वानरोपासकः, तद् यद् भक्तं प्रथमम् आगच्छेत्, भक्तं नाम अन्नं, पक्वम् अन्नं, ओदनकणः, यद् भक्तं प्रथमम् आगच्छेत्, हस्ते प्रथमम् आगच्छेत् तद् होमीयं, तस्य होमः कर्तव्यः। आदौ परिवेशितं आदौ परिवेशितम् इत्युक्ते आदौ परिवेशितमित्येव। तत्र यद् आगच्छेत्, हस्ते आगच्छेत् तत् होमीयं, तस्य होमः कर्तव्यः। होमः कर्तव्यो नाम कः अयं होमः, मुखे स्थापनमेव। तद् होमीयं। स यां प्रथमाम् आहुतिं जुहुयात्, अयम् आहुतिरेव, इयं मुखे स्थापनं आहुतिरेव, आहुतिं जुहुयात्, तां जुहुयात् प्राणाय स्वाहा इति। तेन किं भवति, प्राणस्तृप्यति, प्राणे तृप्यति, चक्षुस्तृप्यति, चक्षुस्तृप्यत्यादित्यस्तृप्यत्यादित्ये तृप्यति, द्यौस्तृप्यति, दिवि तृप्यन्त्यां यत्किञ्चित् द्यौश्चादित्यश्चाधितिष्ठत् तत्तृप्यति, तस्य अनुतृप्तिं तृप्यति प्रजया पशुभिरन्नाद्येन तेजसा ब्रह्मवर्चसेनेति। इदं छन्दोगाः सामवेदिनः भोजनकाले भोजनमन्त्रत्वेन इमं भागं पठन्ति। अथ यां द्वितीयां जुहुयात्, द्वितीयां जुहुयात्, तत्कथं, व्यानाय स्वाहेति, व्यानस्तृप्यति, व्याने तृप्यति, श्रोत्रं तृप्यति, श्रोत्रे तृप्यति, चन्द्रमास्तृप्यति। अहं न पठामि, एवमेव रीतिः अग्रे। अथ यां तृतीयां जुहुयात्। नारायणः विजयन् अत्रत्यः, तत्रैव अस्ति इत्यतः। जानाति वा? अस्तु इति मन्ये। प्रतिदिनं छन्दोगपाठशालायां अस्ति। मया श्रुतमस्ति, मया बहुवारं श्रुतं, भवता न श्रुतं वा? बहु श्रुतं। तदेव तस्मादेव उच्यते सः। भवता न श्रुतं चेत् कथम्? अतः मया एव श्रुतमस्ति। अतः इदं तत्र भोजनकाले पठन्ति ते। प्राणे तृप्यति, चक्षुस्तृप्यति, चक्षुषि तृप्यन्ति, आदि एवं क्रमेण गच्छति। अथ यां द्वितीयां जुहुयात्, व्यानाय स्वाहेति, व्यानस्तृप्यति, व्याने तृप्यति, श्रोत्रं तृप्यति, श्रोत्रे तृप्यति, एवं क्रमेण गच्छति। अनन्तरं अथ यां तृतीयां जुहुयात्, तां जुहुयात् अपानाय स्वाहेति। क्रमे वैलक्षण्यमस्ति, क्रमे वैपरीत्यं दृश्यते। तद् कथं समाधातव्यम् इति न ज्ञायते। भाष्यमेव नास्ति। प्राणाय स्वाहा अपानाय स्वाहा इति आगच्छति। प्राणाय स्वाहा, व्यानाय स्वाहा, अपानाय स्वाहा इति सामगानम् इति अस्ति। सामगानां तथा स्यात्। क्रमः अस्ति। तथैव एवमस्ति वा तेषाम्? एवं प्राणाय स्वाहा, अपानाय स्वाहा इति अस्माकम्। एवं तेषां प्राणाय, यानाय, अपानाय, उदानाय। समीचीनं, समीचीनम्। एतत् मया नूतनतया ज्ञायते। तर्हि अत्र एतत् प्रमाणीकृत्य ते कुर्वन्ति। सम्यक् सम्यक्। अपाने तृप्यति, वाक् तृप्यति, वाचि तृप्यन्त्याम् इत्यादि क्रमेण। अथ यां चतुर्थीं जुहुयात्, तां जुहुयात् समानाय स्वाहेति, समानस्तृप्यति, समाने तृप्यति, मनस्तृप्यति, मनसि तृप्यति, पर्जन्यस्तृप्यति इत्यादि पूर्ववत्। अथ यां पञ्चमीं जुहुयात्, तां जुहुयात् उदानाय स्वाहेति, उदानस्तृप्यति, उदाने तृप्यति, त्वक् तृप्यति, त्वचि तृप्यन्त्यां वायुस्तृप्यति इत्यादि पूर्ववत्। एतावता जातं। स य इदम्
अविद्वान् अग्निहोत्रं जुहोति एतम् इदानीम् उपासनस्य स्तुतिः क्रियते अर्थवादः एतत् उपासनं विनापि प्राणाय स्वाहा इति कर्तुं न शक्यते वा अवश्यं शक्यते परन्तु एतद् उपासनपूर्वकं यः करोति तस्य विशिष्टफलम् इति वक्तुम् उपासनस्य स्तुतिं करोति अर्थवादः य एतं स य इदम् अविद्वान् इदम् उपासनम् अकुर्वन् अग्निहोत्रं जुहोति अग्निहोत्रशब्देन प्राणाग्निहोत्रम् उक्तम् इदं भोजनकालीनम् इदम् उक्तं मुख्याग्निहोत्रं न यः एवम् अग्निहोत्रं जुहोति यथा अंगारान् अपोह्य भस्मनि जुहुयात् तद्वत् तत् स्यात् अंगारान् सर्वान् निष्कास्य भस्मनि होमं कुर्यात् चेत् किं भवति व्यर्थं भवति किल अंगारेषु होमः कर्तव्यः नैव उपयोगाय नास्ति व्यर्थं भवति तद्वदेव सः करोति इति जातम् इति स्तुतिः तस्य निन्दया स्तुतिः क्रियते अथ य एतदेवं विद्वान् अग्निहोत्रं जुहोति एवं विद्वान् यः अग्निहोत्रं जुहोति एतादृश उपासनपूर्वकं यः प्राणाग्निहोत्रम् अनुतिष्ठति तस्य सर्वेषु लोकेषु सर्वेषु भूतेषु सर्वेषु आत्मसु हुतं भवति सः अत्रैव हुतवान् होमं कृतवान् इति न सर्वेषु सर्वत्र होमं कृतवान् इव भवति तद् इति सर्वात्मभावरूपं फलम् अनेन सूच्यते किञ्च इति भाष्यकारी किञ्च इति भाष्यसङ्गतिः तद् यथा इषीकातूलम् अग्नौ प्रोतं प्रदूयेत एवगंहास्य सर्वे पाप्मानः प्रदूयन्ते इदमपि सिद्धान्तिनां परमात्मनि लिङ्गम् एवं यः करोति वैश्वानरोपासनं करोति तस्य सर्वे पाप्मानः प्रदूयन्ते पापं नाशः सर्वपापविनाशः उच्यते एतगं यथा इषीकातूलम् अग्नौ प्रोतं प्रदूयेत इषीकातूलं तृणविशेषः तत् अग्नौ प्रोतं निक्षिप्तं यथा भस्मीभवति तद्वत् अस्य सर्वे पाप्मानः प्रदूयन्ते य एतदेवं विद्वान् अग्निहोत्रं जुहोति इत्युक्ते एवं भोजनं करोति इत्यर्थः अग्निहोत्रं प्रकृताग्निहोत्रं तस्मादुह एवं वित् यद्यपि चण्डालाय उच्छिष्टं प्रयच्छेत् आत्मनि हैवास्य तत् वैश्वानरे हुतगं स्यादिति तदेष श्लोकः एवं उपासकः एवंविधः यः उपासकः सः चण्डालाय उच्छिष्टं प्रयच्छेत् चण्डालाय प्रयच्छेत् तदपि उच्छिष्टं प्रयच्छेत् उच्छिष्टं वा भवतु चण्डालाय अपात्रे वा दीयताम् आत्मनि हैवास्य वैश्वानरे हुतगं स्यात् सः आत्मन्येव हुतवान् स्वस्यैव कृते हुतवान् भवति इति तदपि सफलं भवति इति स्यादिति तदेष श्लोकः सोऽपि अयं होम एव भवति यथा इह क्षुदिता बाला मातरं पर्युपासते एवगं सर्वाणि भूतानि अग्निहोत्रमुपासते इत्यग्निहोत्रमुपासते इति यथा इह क्षुधिता बालिका मातरं पर्युपासते मातरमेव अनुगच्छति एवं सर्वाणि भूतानि अग्निहोत्रमुपासते अत्र भाष्यं पठामि यथा इह लोके क्षुधिता बुभुक्षिता बाला मातरं पर्युपासते कदा नो माता अन्नं प्रयच्छति इत्येवम् आकाङ्क्षावती भवति एवं सर्वाणि भूतानि अन्नादान्येवं विधः अग्निहोत्रं भोजनमुपासते इत्युक्ते अयं कदा भोजनं करोति इत्येवं प्रतीक्षमाणाः भवन्ति इत्यर्थः अयम् अग्निहोत्र उपासकः इत्युक्ते वैश्वानरोपासनपूर्वकं यः भोजनं करोति सः कदा भोजनम् आरभते इत्येवं प्रतीक्षमाणाः सर्वे भुवने सर्वे भवन्ति इत्यर्थवादमुखेन किं सूच्यते इति भाष्यकाराः वदन्ति सर्वात्मभावं प्रति गच्छति एवं सर्वाणि भूतानि अन्नादानि एवं विधः अग्निहोत्रं भोजनम् उपासते कदा नु असौ भोक्ष्यते इति अयं कदा भोजनं करिष्यति इत्येवम् अन्नादानि भूतानि प्रतीक्षां कुर्वन्ति किमर्थं जगत्सर्वं विद्वद्भोजनेन तृप्तं भवति इत्यर्थः अस्य भोजनेन सर्वं जगत् तृप्तं भवति एतत् कथम् इत्युक्ते अर्थवादमुखेन अस्य सर्वात्मभावः सूच्यते इति एतत् सूचना एव तत्र भगवतः तत्र भागवते भारते च कथा वनवासकाले काचन कथा श्रूयते खलु भगवती भुक्ते सर्वे तृप्ता भवन्ति इति तत्र दुर्वासाः
किं वनवासकाले परीक्षार्थम् आगतवान् इत्यादि काचन कथा प्रसिद्धा अस्ति। एवञ्च विदुषि भुक्ते सर्वे तृप्ताः भवन्ति तत्र उच्यते किल। एवं समाप्तम् एतावत्पर्यन्तं प्रकरणम्। इदानीं वस्तुतः सर्वेषां तृप्तिर्जायते इति वक्तुं न शक्यते। तद् मास्तु नाम परन्तु अर्थवादमुखेन इदं सूच्यते इति अस्य सर्वात्मभावः सूच्यते तावदेव। तत्रापि सर्वात्मभावः कथम् अयं विराडात्मा भवति इति कृत्वा सर्वात्मकत्वं भवति वा उत विद्वान् भवति ब्रह्मविद्वान् भवति इति कृत्वा जीवन्मुक्तो भवति तेन सर्वात्मभावः आलोचनीयम्। एतत् सर्वम् इदानीं मया प्रकरणं पठितम्। इदानीं स्वातन्त्र्येण व्युत्पत्त्या पश्यन्तु अत्र कतिचित् परमात्मलिङ्गानि मध्ये स्वल्पमिव पतितानि वर्तन्ते। विचार्यमाणे अत्र पूर्वपक्षस्य अवकाशः अस्ति। इदानीं प्राणाग्निहोत्रम् उक्त्वा तत्सम्बन्धी इदम् उपासनं कीर्तितमस्ति। तत्र किञ्चित् वर्णनं कृतं तत्र द्विमूर्धत्वादिकं परमात्मनि सङ्गच्छते इति वयं वदामः। परन्तु प्रकारान्तरेण किञ्चित् चिन्त्यते चेत् इदम् अग्नेः उपासनम् इत्यपि स्यात् खलु। जाढराग्नेः उपासनं वैश्वानरशब्दः अग्नौ अपि प्रसिद्धः वर्तते। तर्हि वैश्वानरस्य उपासनं नाम वैश्वानरः यः जाढराग्निः तस्य इदम् उपासनं विशिष्टरूपेण आरोपं कृत्वा इदम् उपासनं यतः भोजनकालीन अग्निहोत्रं प्रकृत्य इदम् उपासनं कर्तव्यत्वेन विहितमस्ति। तर्हि जाठरो अग्नेरेव इदम् उपासनम् इति अयं पक्षः पूर्वपक्षिणाम् अभिप्रायः सम्यक् दृढीकर्तुं शक्यते। अतः स एव मुख्यपूर्वपक्षः अन्यत् सर्वं सम्भवन्मात्रेण पूर्वपक्षः इत्येव। जाठराग्निः अथवा तदभिमानिनी देवता इति वा तदपि वक्तुं शक्यते। जीवोपासनं तु अत्यन्तं सम्भवन्मात्रेण उक्तं तावदेव। एवञ्च अचेतनप्रधानमित्यपि कश्चित् पक्षः केवलं निराकृतः पूर्वपक्षिणः। तत्सर्वम् अत्यन्तं दूरनिरस्ताः पक्षाः ते भवन्ति। परन्तु परमात्मा एव अत्र उपास्यः इति झटिति निर्णेतुं न शक्यते इत्येव। अतः अवश्यं विचारः कर्तव्यः इति विचारे प्रविशामः। इदानीं किञ्चित् उक्त्वा समापयामि। प्रथमतः आपाततः एव सिद्धान्तः क्रियते अनन्तरं पुनः विशिष्टरूपेण पूर्वपक्षः उत्थाप्यते अस्ति अस्मिन् अधिकरणे तावदेव अस्ति। वेगेन अवगन्तुं शक्यते विषयस्तु सर्वैरपि अवगतः। इदानीं संशयश्च 5 कोटिकः संशयः सम्भाव्यते। अत्र पूर्वपक्षः उच्यते तावत्पर्यन्तं ह्यः पठितम्। किं तावत् प्राप्तं जाठरोऽग्निरिति कुतः तत्र हि विशेषेण क्वचित् प्रयोगो दृश्यते। अयं शब्दः इदानीं सर्वसाधारणः वर्तते वैश्वानरशब्दः। तस्य विशेषेण प्रयोगः जाठराग्नौ दृश्यते। अयमग्निर्वैश्वानरो योऽयम् अन्तः पुरुषे येनेदम् अन्नं पच्यते यदिदमद्यते। अत्र स्पष्टं वैश्वानरशब्देन जाठरः अग्निः उक्तः इति स्पष्टमस्ति। अथवा अग्निमात्रं वा स्यात् विशिष्य जाठराग्निः इत्यनुक्त्वा अग्नित्वावच्छिन्नम् अत्र वैश्वानरशब्देन उच्यते इति वा स्यात्। सामान्येनापि प्रयोगदर्शनात् विश्वात्मा अग्निं भुवनाय देवा वैश्वानरं केतुम् अह्नाम् अकृण्वन् इति। अत्र विश्वात्मा किं कृतवान् भुवनस्य अनुग्रहाय अग्निं विश्वात्मा अग्निं भुवनाय देवाः विश्वात्मा इति न विश्वस्मा इति अस्ति। मया अन्यथा पठितं विश्वस्मै इति छेदः। विश्वस्मै भुवनस्य विश्वस्मै भुवनाय सर्वलोक अनुग्रहाय इत्यर्थः। अग्निं देवाः किमकुर्वन् देवाः अग्निं वैश्वानरम् अग्निं केतुम् अह्नाम् अकृण्वन् अह्नां केतुम् अकृण्वन् सूर्यरूपेण तत्र परिकल्पितवन्तः इत्यर्थः। दिवाकालस्य केतुः इव अह्नां केतुरिव अग्निं सूर्यं कृत्वा स्थापितवान्। अग्निविशेषः खलु सः तेजोविशेषः इति कृत्वा तत्र केवलं जाठराग्निः इति विवक्षा नास्ति। अग्निं नाम अग्नित्वावच्छिन्नं पदम् अत्र वैश्वानरशब्दः अग्नित्वावच्छिन्नपरः। एवञ्च तेजोविशेषं तेजसः तेजोभूतं
विशेषरूपेण सूर्यरूपेण तत्र अह्नां केतुः इति आकाशे स्थापितवन्तः देवाः इति वर्तते। अथवा अग्निशरीरा वा देवता स्यात्, अग्न्यभिमानिनी देवता अत्र वैश्वानरशब्देन उच्यते इति वा स्यात्। तत्रापि प्रयोगदर्शनात्, तस्यामपि प्रयोगदर्शनात् वैश्वानरस्य सुमतौ स्याम राजा हि कं भुवनानाम् अभिश्रीः। वैश्वानरस्य सुमतौ स्याम इत्यस्ति। यस्मात् कं सुखप्रदो भुवनानां राजा वैश्वानरः अभिमुखा श्रीरस्येति अभिश्रीः। वैश्वानर अभिमुखा श्रीः अस्य इति अभिश्रीः ईश्वरः। तस्मात् तस्य वैश्वानरस्य सुमतौ वयं स्याम, शोभनबुद्धौ वयं स्याम। वैश्वानरस्य बुद्धौ वयं स्याम इत्युक्ते वैश्वानरस्य तत्र बुद्धिः इति कथनेन चेतना देवताग्राह्या, तस्य बुद्धौ एवं अनुग्रहबुद्धौ वयं पात्रीभूताः स्यामः इति, विषयीभूताः स्याम। तस्य सुमतौ वयं स्यामः इत्युक्ते विषयतासम्बन्धेन स्याम। तस्य तर्हि किं भवति, अत्र वैश्वानरशब्देन देवताग्राह्या, यतः अग्नेः बुद्धिर्नास्ति खलु, तर्हि देवताग्राह्या। सुमतौ स्याम इत्यनेन देवता गृह्यते इति अवगन्तुं शक्यते। अथ आत्मशब्दसामानाधिकरण्यात् उपक्रमे च इदानीं त्रयः पक्षाः उक्ताः। इतः परं किं चिन्तनीयम्, आत्मशब्देन आत्मशब्दसामानाधिकरण्यमस्ति। अथ आत्मशब्दसामानाधिकरण्यात् अत्र वैश्वानरम् आत्मानं राजा हि कं भुवनानाम् अभिश्रीः इत्युक्ते स्याम, सुमतौ स्याम राजा हि कं भुवनानाम् अभिश्रीः। कम् इति सुखपर्यायः। अत्र रत्नप्रभायां व्याख्यानं दृश्यते। यस्मात् सुमतौ स्याम इत्युक्तं खलु, यस्मात् कं सुखप्रदः भुवनानां राजा अभिश्रीः ईश्वरः, तावदेव। तत्र तात्पर्यं नास्ति। अस्तु, अथ आत्मशब्दसामानाधिकरण्यात् अत्र आत्मशब्दः वर्तते, आत्मानं वैश्वानरम् इत्यस्ति। आत्मशब्दसामानाधिकरण्येन वैश्वानरशब्दः प्रयुक्तः वर्तते। तावन्मात्रं न, उपक्रमे, प्रकरणस्य उपक्रमे को न आत्मा किं ब्रह्म, को न आत्मा इति आत्मविषयकजिज्ञासा तेषाम् आसीत् इति ज्ञायते। किं ब्रह्म इति ब्रह्मविषयकजिज्ञासा अपि आसीत् इति ज्ञायते। इति केवल आत्मशब्दप्रयोगात् आत्मशब्दवशेन च वैश्वानरशब्दः परिणयः इत्युच्यते। आत्मशब्दवशेन वैश्वानरशब्दपरिणयः इत्युक्ते वैश्वानरशब्दः आत्मनि यथा स्यात् तथा कल्पितया व्युत्पत्त्या नेयः। विभक्तिविपरिणामः आत्मशब्दार्थपरतया वैश्वानरशब्दः नेयः इत्युच्यते। तथापि शारीरः आत्मा स्यात्। आत्मशब्दसामानाधिकरण्यं कुत्र अस्ति? को न आत्मा इति तन्न अत्र अस्ति। उपक्रमे अस्ति तु, अत्र कुत्र अस्ति? आत्मानमेवं वैश्वानरं सम्प्रत्यध्येषि, आत्मानमेवं वैश्वानरं सम्प्रत्यध्येषि इति प्रश्नवाक्ये अस्ति। तदेव। तर्हि जीवात्मा यथा आत्मा, यथा शारीरः आत्मा यथा वैश्वानरशब्दार्थः स्यात्, तथा वैश्वानरशब्दस्तु यद्यपि तत्र स्वरसो नास्ति, वैश्वानरशब्दस्तु जीवात्मा इत्यर्थे तथा कुत्रचित् प्रयुज्यते इति न अन्यत्र न दृष्टं। तस्मात् परन्तु सः यौगिकः खलु, यौगिकत्वात् कथञ्चित् काचन व्युत्पत्तिः कल्पयितुं शक्यते, कल्पितया व्युत्पत्त्या आत्मपरतया व्याख्यातुं च शक्यते इति एवं नेयः स्यात्। तस्य भोक्तृत्वेन वैश्वानरसन्निकर्षात् जीवात्मा भोक्ता भवति इति कृत्वा वैश्वानरसन्निकर्षः वर्तते। वैश्वानरशब्दस्य यः प्रसिद्धार्थः तेन सम्बद्धः अयं भवति। तर्हि लक्षणा भवतु, लक्षणा वा भवतु, सम्यक् लक्षणा वा कल्पनीया। अपि च तत्र किञ्चित् लिङ्गं जीवपरतया योजने किञ्चित् लिङ्गं च वर्तते इति। प्रादेशमात्रं मया उक्तं किल, प्रादेशमात्रम् इति शब्दो वर्तते। प्रादेशमात्रम् इति च विशेषणस्य तस्मिन् उपाधिपरिच्छिन्ने सम्भवात्। तद् अग्नौ अपि भवति,
अग्नौपि भवति जाठराग्नौपि भवति अग्नौपि भवति जीवेपि भवति प्रादेशमात्रम् इति विशेषणस्य तस्मिन् उपाधिपरिच्छिन्ने जीवे सन्निकर्षः इत्युक्ते वैश्वानरः अग्निः तस्य जठरे वर्तते इति कृत्वा सन्निकर्षो अस्ति एवं तदेव सम्भवात् तस्मात् न ईश्वरो वैश्वानरः परमेश्वरः अत्र वैश्वानरशब्देन ग्रहीतुं न शक्यते यतः परिच्छिन्नपरिमाणवत्वं श्रूयते प्रादेशमात्रत्वं परमात्मनः अपि अन्यत्र उच्यते खलु आराग्रमात्रो ह्यवरोपि दृष्टः अस्ति भवतः तम् उपासनार्थं परिकल्प्यते इति सर्वत्र वक्तुं शक्यते तावद्दूरं किमर्थम् उपासनार्थं परिकल्प्यते इति तु समाधानं सर्वत्र स्थितमेव तस्मिन् समाधाने स्थितेपि सर्वत्र पूर्वपक्षी तत् उपासनार्थं कल्पितमिति कथनीयं खलु तदालोच्य सर्वत्र जीवपक्षम् आनेतुं सर्वत्र तस्मिन् समाधाने स्थिते सत्यपि पूर्वपक्षी मुख्यया वृत्त्या योजयितुं यत्नं करोत्येव सर्वत्र इदं प्रत्यधिकरणम् अस्माभिः दृश्यते एवं प्राप्ते ततः इदमुच्यते यानि सामान्यतः समाधानं वक्तुमेव इदं सूत्रं विशिष्य पुनः चिन्ता आरभ्यते एव अनेन सूत्रेण यत् समाधानम् उक्तं तेन सर्वं सिद्ध्यति इति तु न मन्तव्यम् अग्रे पुनः विचारः आरभ्यते एवं प्राप्ते ततः इदमुच्यते वैश्वानरः साधारणशब्दविशेषादिति सूत्रं वैश्वानरः परमात्मा भवितुमर्हति कुतः साधारणशब्दविशेषात् इत्युक्ते किमपि नास्ति विशेषाः परमात्मधर्माः इह केचन श्रूयन्ते इत्येव उपास्यत्वेन निर्दिष्टाः ये धर्माः ते परमेश्वरस्यैव विशेषधर्माः इतरव्यावर्तकाः भवन्ति तस्मात् अत्र परमात्मा एव ग्राह्यः इति अन्यत्रापि यथा पूर्वाधिकरणे अन्यत्र अनेकेषु अधिकरणेषु यथा परमात्मधर्मान् आदाय सिद्धान्तः क्रियते तत्र सिद्धान्तयुक्तौ कोऽपि विशेषो नास्ति सा एव युक्तिः अत्रापि उच्यते अन्ये केचन विशेषाः अस्मिन् अधिकरणे सन्ति तदर्थम् अधिकरणम् अन्यथा अस्य पुनरारम्भे कृत्यं न स्यात् वस्तुगत्या प्रत्येकस्य अधिकरणस्य गतार्थता कथं वारणीया इत्यत्र काचन चिन्ता पुनः कर्तव्या तां चिन्तां पृथगेव अहम् अग्रे उपस्थापयिष्यामि इदानीं तु यथाश्रुतं पठामः सिद्धान्तं पठित्वा समापयामि अत्र सूत्ररचनं किमर्थम् एवं कृतम् इत्युक्ते पूर्वपक्षसूचनाय सूत्रकारस्य सूत्ररचने विशिष्टपदसन्निवेशः किमर्थं क्रियते इत्युक्ते सन्दर्भसूचनाय कदाचित् केवलं सिद्धान्तसूचनाय इत्येव न सन्दर्भः कः कुत्रत्य सन्दर्भः विचार्यते इति सूचनीयं खलु तदर्थं पदविशेषप्रयोगः पूर्वपक्षयुक्तिसूचनाय अत्र पूर्वपक्षयुक्तिरासीत् वैश्वानरशब्दः सर्वत्र साधारणः इति तर्हि साधारणशब्दस्य श्रवणात् पूर्वपक्षः तत्रापि किं भवति अन्तर्याम्यधिकरणे अन्तर्यामी इति कश्चन यौगिकशब्दः सः यमनयोगात् कः भवितुमर्हति इति विचारः कृतः अत्र केवलं यौगिकशब्दः अयमित्येव न योगः वर्तते रूढिश्च अस्ति योगरूढशब्दः अनेकत्र रूढिरस्ति वैश्वानरशब्दः योगेन बहुत्र नेतुं शक्यः योगरूढ्या क्वचित् जाठराग्नौ प्रयोगः अस्ति अग्निदेवतायां प्रयोगः अस्ति परमेश्वरेपि प्रयोगः अस्ति पूर्वपक्षे दर्शितं किल अग्निसामान्ये प्रयोगः अस्ति परमेश्वरेपि अस्ति प्रदर्शयिष्यते सिद्धान्तिनः एवञ्च अन्तर्यामी शब्द अपेक्षया अस्य विशेषो वर्तते साधारणशब्दविशेषादित्यस्य विग्रहः साधारणशब्दयोर्विशेषः साधारणशब्दविशेषः इति अतः यस्मादेवं पूर्वपक्षः सूचितः तस्मात् उत्सूत्रं पूर्वपक्षः इति नास्ति नाम सूत्रं पूर्वपक्षः इत्येव वक्तव्यम् उत्सूत्रं पूर्वपक्षः इत्युक्ते पूर्वपक्षसूत्रम् इति किञ्चित् विशिष्य सूत्रं नास्ति चेत् इति तावदेव सूच्यते इत्येतावन्मात्रेण तत्र तथा न वदामः सूच्यते एव साधारणशब्दयोर्विशेषः साधारणशब्दविशेषः व्याख्यानं क्रियते यद्यप्येतौ उभौ अपि आत्मवैश्वानरशब्दौ अत्र साधारणशब्दयोः इति द्विवचनं द्वौ साधारणशब्दौ एकः वैश्वानरशब्दः सः त्रिषु साधारणः अन्यः आत्मशब्दः
सः द्वयोः साधारणः जीवे परमात्मनि च इत्येवं स्वरूपेपि साधारणः अस्तु स्वरूपम् इति विशिष्य कश्चन पूर्वपक्षः न भवति किल अतः जीवात्मा इति स्वीकृतं न अचेतनप्रधानस्य पूर्वपक्षः अस्ति इति त्वं तर्हि तदग्रे आं पश्यामः आलोचनीयम् एवञ्च यद्यप्येतौ उभौ आत्मवैश्वानरशब्दौ साधारणशब्दौ वैश्वानरशब्दस्तु त्रयस्य साधारणः आत्मशब्दश्च द्वयस्य तथापि विशेषो दृश्यते इत्युक्ते साधारणशब्दसम्बन्धी कश्चन विशेषः साधारणशब्दसम्बन्धी कश्चन विशेषशब्दः अपि अत्र अस्ति न केवलं साधारणशब्दः साधारणशब्दम् आदाय पूर्वपक्षः प्रतीयते परन्तु विशेषशब्दमादाय सिद्धान्तोऽपि कर्तुं शक्यते इत्याशयः तर्हि साधारणशब्दसम्बन्धी विशेषशब्दोऽपि वर्तते इति आशयः सूत्रस्य तथापि विशेषो दृश्यते तेन शब्देन विशेषशब्देन उपस्थापितः विशेषोऽपि दृश्यते येन परमेश्वरपरत्वं तयोरभ्युपगम्यते कः विशेषः तस्य हवा एतस्य आत्मनो वैश्वानरस्य मूर्धैव सुतेजाः इत्यादि नाम रूपोपन्यासाच्च इति पूर्वसूत्रे पूर्वाधिकरणे उक्तः यः न्यायः स एव पूर्वाधिकरणे अदृश्यत्वादिगुणको धर्मोक्तेः रूपोपन्यासाच्च विशेषणभेदव्यपदेशाभ्यां च नेतरौ रूपोपन्यासाच्च इत्युक्तं खलु अग्निर्मूर्धा चक्षुषी चन्द्रसूर्यौ इदं किं सर्वात्मकस्य परमेश्वरस्यैव रूपम् इति तदेव अत्रापि उच्यते तदेव रूपम् अत्रापि दृश्यते एवञ्च परमेश्वरस्य यद् रूपम् अन्यत्र प्रसिद्धं वर्ण्यते तदेव अत्र प्रत्यभिज्ञायते इत्याशयः तस्य हवा एतस्य आत्मनो वैश्वानरस्य मूर्धैव सुतेजा इत्यादि अत्र हि परमेश्वर एव द्विमूर्धत्वादिविशिष्टः अवस्थान्तरगतः प्रत्यगात्मत्वेन उपन्यस्तः आध्यानाय इति गम्यते अत्र आत्मनो वैश्वानरस्य इति किमर्थम् उक्तम् इत्युक्ते एवं विशिष्टः यः वैश्वानरः सः प्रत्यगात्मा इति जीवब्रह्म ऐक्यञ्च सूच्यते उपासना विषयतया एव यद्यपि इदं तत्त्वनिर्धारणाय आगतं प्रकरणं न परन्तु उपासनार्थम् आगतं प्रकरणमपि जीवब्रह्म ऐक्यसूचनं करोति उपास्यत्वेन सूच्यते आत्मनो वैश्वानरस्य किं भवति चेतनपरः आत्मशब्दः इदं ज्ञातव्यं चेतनपरः आत्मशब्दः यदा उपपदं विना प्रयुज्यते तदा जीवात्मा ग्राह्यः आत्मशब्दः स्वरूपपरोप्यस्ति चेतनपरोप्यस्ति तत्र चेतनपरः आत्मशब्दः यदा उपपदं विना परमात्मा इत्यादि उपपदं विना केवलम् आत्मा आत्मा इति उच्यते तदा जीवात्मा एव गृह्यते प्रत्यगात्मा ग्राह्यः इत्येव आत्मानम् अयमात्मा ब्रह्म अयमात्मा इति जीवात्मा खलु गृह्यते अयमात्मा ब्रह्म महावाक्यम् आत्मा इति जीवात्मा आत्मनः स्वरूपम् इत्युक्ते जीवात्मनः स्वरूपम् इत्येव लभ्यते सर्वत्र एवं द्रष्टुं शक्यते अत्रापि आत्मानं वैश्वानरम् उपास्ये इति किमर्थम् उक्तम् इत्युक्ते जीवब्रह्म ऐक्यं सूचयन् उपासनं विधत्ते तत् उपासनेपि विषयी भवति इत्येतदर्थं यद्यपि तस्य तत्त्वं तथैव इति निर्धारणम् अत्र अस्मिन् प्रकरणे न भवति उपासनाप्रकरणमिति कृत्वा तत्त्वज्ञानप्रकरणं न तथापि तथा च किं जातम् उपक्रमे विद्यमान को न आत्मा किं ब्रह्म इति तत् पृथक् पदार्थद्वयं न एक एव पदार्थः इति सूच्यते खलु ऐक्यं सूच्यते परस्परव्यावृत्त्यर्थम् आत्मा ब्रह्म इति पदद्वयम् इत्यपि वर्णयन्ति आत्मपदेन प्रत्यक्त्वं सूच्यते ब्रह्मपदेन व्यापकत्वं सूच्यते केवलम् आत्मपदप्रयोगे सः परिच्छिन्नक पदार्थः खलु अनुभूयते परिच्छेदव्यावृत्त्यर्थं ब्रह्मपदं परोक्षत्वव्यावृत्त्यर्थम् आत्मपदं महावाक्येषु एवं ऐक्यबोधकेषु वाक्येषु एवं चिन्मात्रस्य तत्र परोक्षत्वव्यावृत्त्यर्थम् आत्मपदं परिच्छिन्नत्वव्यावृत्त्यर्थं ब्रह्मपदम् एवं परस्परव्यावर्तनं क्रियते एवमस्ति अस्तु
अत्र हि परमेश्वर एव द्विमूर्धत्वादिविशिष्टः अवस्थान्तरगतः प्रत्यगात्मत्वेन उपन्यस्तः ध्यानाय उपन्यस्तः यद्यपि ज्ञानाय नोपन्यस्तः परन्तु स एव परमेश्वर आध्यानम् उपासनं ध्यानाय उपन्यस्त इति गम्यते कारणत्वात् इत्यस्य अर्थः कः सर्वकारणत्वप्रयुक्तसर्वात्मकत्वस्य तत्रैव उपपत्तेः इति सर्वजगत्कारणत्वप्रयुक्तं यत् सर्वात्मकत्वं तदेव इह प्रत्यभिज्ञायते तदेव खलु मुख्यं सर्वात्मकत्वं भवति अतः कारणत्वात् कारणस्य हि सर्वाभिः कार्यगताभिरवस्थावत्वात् द्विलोकाद्यवयवत्वम् उपपद्यते अवयवत्वम् उपपद्यते इति सर्वकारणत्वात् अयं सर्वात्मको वर्तते तस्मात् सर्वात्मकस्य अस्य किञ्चित् स्वरूपमादाय सर्वाभिः अवस्थाभिः अयमेव स्थितः इति स्थिते तत्र कञ्चन विशेषं पुरस्कृत्य उपासनं विधातुं शक्यते यः सर्वेषु लोकेषु सर्वेषु भूतेषु सर्वेषु आत्मसु अन्नमत्ति इति च सर्वलोकाद्याश्रयं फलं श्रूयमाणं परमकारणपरिग्रहे सम्भवति एवं हास्य सर्वे पाप्मानः प्रदूयन्ते इति च तद्विदः सर्वपापप्रदाहणश्रवणं तदपि प्रदाहश्रवणं सर्वपापनाशश्रवणमपि परमात्मपरिग्रहे घटते को न आत्मा किं ब्रह्म इति च आत्मशब्दब्रह्मशब्दाभ्याम् उपक्रमः इत्येवमादि अयम् उपक्रमोऽपि लिङ्गम् इत्येवमादीनि लिङ्गानि परमेश्वरमेव अवगमयन्ति तस्मात् परमेश्वर एव वैश्वानरः सिद्धान्तः जातः अस्तु समापयामि ओम